श्री पुरुषोत्तम सहस्रनाम स्तोत्रम्। पुराण पुरुषो विष्णुः पुरुषोत्तम उच्यते। नाम्नां सहस्रं वक्ष्यामि तस्य भागवतोद्धृतं। यस्य प्रसादाद् वागीशाः प्रजेशा विभवोन्नताः क्षुद्रा अपि भवन्त्याशु श्रीकृष्णं तं नतोऽस्म्यहम्। अनन्ता एव कृष्णस्य लीला नाम प्रवर्तिकाः उक्ता भागवते गूढा प्रकटा अपि कुत्रचित्। अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः। सहस्रं यैस्तु पठितैः पठितं स्यात् शुकामृतम्। कृष्ण नाम सहस्रस्य ऋषिरग्निर्निरूपितः। गायत्री च तथा छन्दो देवता पुरुषोत्तमः। विनियोगः समस्तेषु पुरुषार्थेषु वै मतः। बीजं भक्तप्रियः शक्तिः सत्यवागुच्यते हरिः। भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः। अवतारित भक्तांशः कीलकं परिकीर्तितम्। अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतं। पुरुषो ध्यानमन्त्रोक्तं सिद्धिः शरणसंस्मृतिः। अथ प्रथम स्कन्धीयनामानि। श्रीकृष्णः सच्चिदानन्दो नित्यलीला विनोदकृत्। सर्वागम विनोदी च लक्ष्मीशः पुरुषोत्तमः। आदिकालः सर्वकालः कालात्मा माययावृतः। भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः। नाम लीलापरो विष्णुर्व्यासात्मा शुकमोक्षदः। व्यापी वैकुण्ठदाता च श्रीमद्भागवतागमः। शुकवागमृताब्धिन्दुः शौनकाद्यखिलेष्टदः। भक्तिप्रवर्तकस्त्राता व्यासचिन्ताविनाशकः। सर्वसिद्धान्त वागात्मा नारदाद्यखिलेष्टदः। अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः। मुक्तोपसृप्यः पूर्णात्मा मुक्तानां रतिवर्धनः। भक्तकार्येकनिरतो दौन्यस्त्रविनिवारकः। भक्तस्मय प्रणेता च भक्तवात् परिपालकः। ब्रह्मण्य देवो धर्मात्मा भक्तानां च परीक्षकः। आसन्न हितकर्ता च माया हितकरः प्रभुः। उत्तरा प्राणदाता च ब्रह्मास्त्र विनिवारकः। सर्वतः पाण्डवपतिः परीक्षिच्छुद्धिकारणं। गूढात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः।
कुन्तिस्तुत्यः प्रसन्नात्मा परमाद्भुतकार्यकृत् विश्वमुक्तिप्रदः स्वामी भक्तमोहनिवारकः सर्वावस्थासु संसेव्यः समः सुखहितप्रदः कृतकृत्यः सर्वसाक्षी भक्तस्त्रीरतिवर्धनः सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक् अनन्यपुरुषस्वामी द्वारकाभाग्यभाजनम् बीजसंस्कारकर्ता च परीक्षितज्ञानपोषकः सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः पाण्डवानां मोक्षदाता परीक्षितभाग्यवर्धनः कलिनिग्रहकर्ता च धर्मादीनां च पोषकः सत्सङ्गज्ञानहेतुश्च श्रीभागवतकारणम् प्राकृतादृष्टमार्गश्च श्रोतव्यः सकलागमैः द्वितीयस्कन्धीयनामानि कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः अनेकमार्गकर्ता च नानाविधगतिप्रदः पुरुषः सकलाधारः सत्त्वैकनिलयात्मभूः सर्वध्येयो योगगम्यो भक्तिग्राह्यः सुरप्रियः जन्मादि सार्थककृतिः लीलाकर्ता पतिः सताम् आदिकर्ता सत्त्वकर्ता सर्वकर्ता विशारदः नानावतारकर्ता च ब्रह्माविर्भावकारणम् दशलीलाविनोदी च नानासृष्टिप्रवर्तकः अनेककल्पकर्ता च सर्वदोषविवर्जितः तृतीयस्कन्धीयनामानि वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः तीर्थकीर्तिर्भक्तिगम्यो भक्तानुशयकार्यकृत् भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः गुणातीतो नवद्यात्मा सर्गलीलाप्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः मायाप्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्मूर्तिश्चतुर्धा भूतभावनः रजः प्रवर्तको ब्रह्मा मरीच्यादिपितामहः वेदकर्ता यज्ञकर्ता सर्वकर्ता मितात्मकः अनेक सृष्टिकर्ता च दशधा सृष्टिकारकः यज्ञांगो यज्ञवाराहो
भूधरो भूमिपालकः शेतुर्विधरणो जैत्रो हिरण्याक्षान्तकः शूरः दिति कश्यपकामैक हेतु सृष्टिप्रवर्तकः देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् सर्वगर्वप्रहारी च सनकाद्यखिलार्थदः सर्वाश्वासनकर्ता च भक्ततुल्याहवप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकः परः भक्तोन्नतिकरः सर्वप्रकारसुखदायकः नानायुद्धप्रहरणो ब्रह्माशापविमोचकः पुष्टिसर्गप्रणेता च गुणसृष्टिप्रवर्तकः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः शुक्लनारायणः सत्यः कालधर्मप्रवर्तकः ज्ञानावतारः शान्तात्मा कपिलः कालनाशकः त्रिगुणाधिपतिः सांख्यशास्त्रकर्ता विशारदः सर्गदूषणहारी च पुष्टिमोक्षप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिसिद्धान्तवक्ता च सगुणज्ञानदीपकः आत्मदः पूर्णकामो योगात्मा योगभावितः जीवन्मुक्तिप्रदः श्रीमान् नन्यभक्तिप्रवर्तकः कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तम ज्ञानदाता कर्ममार्गनियामकः सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः सिद्धिहेतुः सर्वहेतुः सर्वाश्चर्यैककारणम् चेतनाचेतनपतिः समुद्रपरिपूजितः सांख्याचार्यस्तुतः सिद्धः पूजितः सर्वपूजितः चतुर्थ स्कन्धीयनामानि विसर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः अनंत गुणगंभीरो महापुरुष पूजितः अनंत सुखदाता च ब्रह्मकोटि प्रजापतिः सुधाकोटि स्वास्थ्य हेतुः कामधुक्कोटिकामदः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमहाबलः कोटिन्दो जगदानन्दी शिवकोटिप्रसादकृत् सर्वसद्गुणमाहात्म्यः सर्वसद्गुणभाजनं मन्वादिप्रेरको धर्मो यज्ञनारायणः परः आकूति सुनुदेवेन्द्रो रुचिजन्मा भयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्तिः परायणः
दत्तात्रेयो योगपति योगमार्गप्रवर्तकः अनसूया गर्भरत्न मृषिवंशविवर्धनः गुणत्रय विभागज्ञश्चतुर्वर्ग विशारदः नारायणो धर्मशूनुर्मूर्तिपुण्ययशस्करः सहस्रकवचच्छेदी तपः शारो नरप्रियः विश्वानन्दप्रदः कर्म साक्षी भारतपूजितः अनन्ताद्भुतमाहात्म्यो वदरिस्थानभूषणम् जित्कामो जित्क्रोधो जित्सङ्गो जितेन्द्रियः उर्वशी प्रभवः स्वर्ग सुखदायी स्थितिप्रदः अमानी मानदो गोप्ता भगवच्छास्त्रबोधकः ब्रह्मादिवन्द्यो हंसः श्रीर्मायावैभवकारणं विविधानन्तसर्गात्मा विश्वपूरणतत्परः यज्ञजीवनहेतुश्च यज्ञस्वामिष्टबोधकः नानासिद्धान्तगम्यश्च सप्ततन्तुश्च षड्गुणः प्रतिसर्गजगत्कर्ता नानालीलाविशारदः ध्रुवप्रियो ध्रुवस्वामी चिन्तिताधिकदायकः दुर्लभानन्तफलदो दयानिधिरमित्रः अङ्गस्वामी कृपासारो वैन्यो भूमिनियामकः भूमिदोग्धा प्रजाप्राणपालनैकपरायणः यशोदाता ज्ञानदाता सर्वधर्मप्रदर्शकः पुरञ्जनो जगन्मित्रं विसर्गान्तप्रदर्शकः प्रचेतसां पतिश्चित्र भक्तिहेतुर्जनार्दनः स्मृतिहेतुर्ब्रह्म भावसायुज्यादिप्रदः शुभः पंचम स्कंधीय नामानि विजयी स्थितिलीलाब्धि रच्युतो विजयप्रदः स्वसामर्थ्यप्रदो भक्त कीर्तिहेतुरधोक्षजः प्रियव्रतप्रियस्वामी स्वेच्छावादविशारदः संज्ञगम्यः स्वप्रकाशः सर्वसङ्गविवर्जितः इच्छायां च समर्यादस्त्यागमात्रोपलम्भनः अचिन्त्यकार्यकर्ता च तर्कागोचरकार्यकृत् शृङ्गाररसमर्यादा आग्नेघ्ररसभाजनं नाभीष्टपूरकः कर्म मर्यादादर्शनोत्सुकः सर्वरूपोद्भूततमो मर्यादापुरुषोत्तमः सर्वरूपेषु सत्यात्मा कालसाक्षी शशिप्रभः मेरुदेवी व्रतफल मृषभो भगलक्षणः जगत्सन्तर्पको मेघरूपी देवेन्द्रदर्पः जयन्ती पतिरत्यन्त प्रमाणा शेषलौकिकः शतधान्यस्तभूतात्मा शतानन्दो गुणप्रशुः वैष्णवोत्तमोत्तमः
उत्पादनपरः सर्वधर्मोपदेशकः परहंस क्रियागोप्ता योगचर्याप्रदर्शकः चतुर्थाश्रमनिर्णेता सदानन्दशरीरवान् प्रदर्शितान्यधर्मश्च भरतस्वाम्यपारकृत् यथावत् कर्मकर्ता च संगानिष्टप्रदर्शकः आवश्यक पुनर्जन्म कर्ममार्गप्रदर्शकः यज्ञरूपमृगः शान्तः सहिष्णुः सत्पराक्रमः रहुगणगतिज्ञश्च रहुगणविमोचकः भवाटवी तत्त्ववक्ता बहिर्मुखहिते रतः गयस्वामी स्थानवंश कर्ता स्थानविभेदकृत् पुरुषावयवो भूमि विशेषविनिरूपकः जम्बूद्वीपपतिर्मेरुः नाभिपद्मरुहाश्रयः नानाविभूतिलीलाढ्यो गङ्गोत्पत्तिनिदानकृत् गङ्गामाहात्म्यहेतुश्च गङ्गारूपोऽतिगूढकृत् वैकुण्ठदेहहेत्वम्बु जन्मकृत् सर्वपावनः शिवस्वामी शिवोपास्यो गूढः सङ्कर्षणात्मकः स्थानरक्षार्थमत्स्यादि रूपः सर्वैकपूजितः उपास्य नानारूपात्मा ज्योतिरूपो गतिप्रदः सूर्यनारायणो वेद कान्तिरुज्ज्वलवेशधृक् हंसोऽन्तरिक्षगमनः सर्वप्रसवकारणम् आनन्दकरतावशुधो बुधो वाक्पतिरुज्ज्वलः कालात्मा कालकालश्च कालच्छेदकृदुत्तमः शिशुमारः सर्वमूर्तिरादिदैविकरूपधृक् अनन्तसुखभोगाढ्यो विवरैश्वर्यभाजनम् सङ्कर्षणो दैत्यपतिः सर्वाधारो बृहद्वपुः षष्ठ स्कन्धीयनामानि कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक् उद्धारानर्हगोप्त्रात्मा नामादिप्रेरकोत्तमः अजामिल महादुष्ट मोचकोघविमोचकः धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् सन्मार्ग प्रेरको धर्ता त्यागहेतुरधोक्षजः वैकुण्ठपुरनेता च दाससंवृद्धिकारकः दक्ष प्रसादकृद्धंस गुह्यस्तुति विभावनः स्वाभिप्रायप्रवक्ता च मुक्तजीव प्रसूतिकृत् नारद प्रेरणात्मा च हर्यस्वब्रह्मभावनः शबलाश्वहितो गूढ वाक्यार्थज्ञापनक्षमः गूढार्थः ज्ञापकः सर्वमोक्षानन्दप्रतिष्ठितः
पुष्टिप्ररोहहेतुश्च दासैकज्ञातहृद्गतः शान्तिकर्ता सुहृत्कृत्स्न स्त्रीप्रसूः सर्वकामधेक् पुष्टिवंशप्रणेता च विश्वरूपेष्टदेवता कवचात्मा पालनात्मा वर्मोपचितिकारणं विश्वरूपशिरच्छेदी त्वाष्ट्रयज्ञविनाशकः वृत्रस्वामी वृत्रगम्यो वृत्रव्रतपरायणः वृत्रकीर्ति वृत्रमोक्षो मघवत्प्राणरक्षकः अश्वमेध हविर्भोक्ता देवेन्द्रामीव नाशकः संसारमोचकश्चित्र केतुबोधनतत्परः मन्त्रसिद्धिः सिद्धिहेतुः सुसिद्धिफलदायकः महादेवतिरस्कर्ता भक्तपूर्वार्थनाशकः देवब्राह्मणविद्वेष वैमुख्यज्ञापकः शिवः आदित्यो दैत्यराजश्च मरुत्पतिरचिन्त्यकृत् मरुतां वेदकस्त्राता व्रतात्मा पुंप्रसूतिकृत् सप्तम स्कन्धीयनामानि कर्मात्मा वासनात्मा च ऊतिलीलापरायणः समदैत्यसुरः स्वात्मा वैषम्यज्ञानसंश्रयः देहाद्युपाधिरहितः सर्वज्ञः सर्वहेतुवित् ब्रह्मवाक्स्थापनपरः स्वजन्मावधिकार्यकृत् सद्वासनाहेतुः स्त्रीसत्यो भक्तमोचकः हिरण्यकशिपुद्वेषी प्रविष्टात्मतिभीषणः शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणं दैत्यसिद्धान्तसद्वक्ता तपःसार उदारधिः दैत्यहेतुप्रकटनो भक्तिचिह्नप्रकाशकः सद्द्वेषहेतुः सद्द्वेषवासनात्मा निरन्तरः नैष्ठुर्यसीमा प्रह्लाद वत्सलः सङ्गदोषः महानुभावः साकारः सर्वाकारः प्रमाणभूः स्तम्भप्रसूतिर्निर्हरिर्निःसिंहो भीमविक्रमः विकटास्यो ललज्जिह्वो नखशस्त्रो जवोत्कटः हिरण्यकशिपुच्छेदी क्रूरदैत्यविनाशकः ब्रह्माद्यत्यन्तभयभूर पूर्वाचिन्त्यरूपधृक् भक्त्यैककशान्तहृदयो भक्तस्तुत्यः स्तुतिप्रियः भक्ताङ्गलेहनोद्धूत क्रोधपुञ्जप्रशान्तधिः स्मृतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः गोरूपधार्यमृतपाः शिवकीर्तिविवर्धनः धर्मात्मा सर्वकर्मात्मा विशेषात्माश्रयप्रभुः संसारमग्नस्वोद्धर्ता सन्मार्गाखिलतत्त्ववाक् आचारात्मा सदाचारो मन्वन्तरविभावनः अष्टम स्कन्धीयनामानि स्मृत्याशेषाशुभहरो गजेन्द्रस्मृतिकारणं जातिस्मरणहेत्वेक पूजा भक्तिस्वरूपदः यज्ञो भयान्मनुत्राता विभुर्ब्रह्मव्रताश्रयः
सत्यसेनो दुष्टघाती हरिर्गजविमोचकः वैकुण्ठो लोककर्ता च अजितो मृतकारणम् उरुक्रमो भूमिहर्ता सार्वभौमो बलिप्रियः विभुः सर्वहितैकात्मा विश्वक्सेनः शिवप्रियः धर्मसेतुर्लोकधृतिः सुधर्मान्तरपालकः उपहर्ता योगपतिर्बृहद्भानुः क्रियापतिः चतुर्दशप्रमाणात्मा धर्मो मन्वादिबोधकः लक्ष्मीभोगैकनिलयो देवमन्त्रप्रदायकः दैत्यव्यामोहकः साक्षात् गरुडस्कन्धसंश्रयः लीलामन्दरधारी च दैत्यवासुकिपूजितः समुद्रोन्मथनायत्तो विघ्नकर्ता स्ववाक्यकृत् आदिकूर्मः पवित्रात्मा मन्दराघर्षणोत्सुकः श्वाससैजदब्धिवार्वीचिः कल्पान्तवधिकार्यकृत् चतुर्दशमहारत्नो लक्ष्मीसौभाग्यवर्धनः धन्वन्तरिः सुधाहस्तो यज्ञभोक्तार्तिनाशनः आयुर्वेदप्रणेता च देवदैत्याखिलार्चितः बुद्धिव्यामोहको देव कार्यसाधनतत्परः स्त्रीरूपो मायया वक्ता दैत्यान्तःकरणप्रियः पायितामृतदेवांशो युद्धहेतुस्मृतिप्रदः माली सुमाली वधकृन्माल्यवत्प्राणहारकः कालनेमि शिरच्छेदी दैत्ययज्ञविनाशकः इन्द्रसामर्थ्यदाता च दैत्यशेषस्थितिप्रियः शिवव्यामोहको मायी भृगुमन्त्रस्वशक्तितः बलिजीवनकर्ता च स्वर्गहेतुर्व्रतार्चितः आदित्यानन्दकर्ता च कश्यपादितिसम्भवः उपेन्द्र इन्द्रावरजो वामनो ब्रह्मरूपधृक् ब्रह्मादि सेवितवपुर्यज्ञपावनतत्परः याञ्चोपदेशकर्ता च ज्ञापिता शेषसंस्थितिः सत्यार्थप्रेरकः सर्वहर्ता गर्वविनाशकः त्रिविक्रमस्त्रिलोकात्मा विश्वमूर्तिः पृथुश्रवः पाशबद्धबलिः सर्वदैत्यपक्षोपमर्दकः सुतलस्थापितबलिः स्वर्गाधिकसुखप्रदः कर्मसम्पूर्तिकर्ता च स्वर्गसंस्थापितामरः ज्ञातत्रिविधधर्मात्मा महामीनोऽब्धिसंश्रयः सत्यव्रतप्रियो गोप्ता मत्स्यमूर्तिधृतश्रुतिः शृङ्गबद्धधृतक्षोणिः सर्वार्थज्ञापको गुरुः नवम स्कन्धीयनामानि ईशसेवकलीलात्मा सूर्यवंशप्रवर्तकः सोमवंशोद्भवकरो मनुपुत्रगतिप्रदः अम्बरीशप्रियः साधुर्दुर्वासागर्वनाशकः ब्रह्मशापोपसंहर्ता भक्तकीर्तिर्विवर्धनः इक्ष्वाकुवंशजनकः सगराद्यखिलार्थदः भगीरथमहायत्नो गङ्गाधौताङ्घ्रिपङ्कजः ब्रह्मस्वामी शिवस्वामी सगरात्मजमुक्तिदः खट्वाङ्गमोक्षहेतुश्च रघुवंशविवर्धनः रघुनाथो रामचन्द्रो रामभद्रो रघुप्रियः
अनन्तकीर्तिः पुण्यात्मा पुण्यश्लोकैकभास्करः कौसलेन्द्रः प्रमाणात्मा सेव्यो दशरथात्मजः लक्ष्मणो भरतश्चैव शत्रुघ्नो व्यूहविग्रहः विश्वामित्रप्रियो दान्तस्ताटकावधमोक्षदः वायव्यास्त्राब्धिनिक्षिप्त मारिश्च सुबाहुः वृषध्वजधनुर्भङ्ग प्राप्तसीता महोत्सवः अयोध्यास्थ महाभोग युक्तलक्ष्मीविनोदवान् कैकेयी वाक्यकर्ता च पितृवाक्परिपालकः वैराग्यबोधकोऽनन्य सात्विकस्थानबोधकः अहल्या दुःखहारी च गुहस्वामी स लक्ष्मणः चित्रकूटप्रियस्थानो दण्डकारण्यपावनः सरभङ्गसुतीक्ष्णादि पूजितोऽगस्त्यभाग्यभुः ऋषिसम्प्रार्थितकृतिः विराधवधपण्डितः छिन्नशूर्पणखानासः खरदूषणघातकः एकबाणहतानेक सहस्रबलराक्षसः मारीचघाती नियत सीतासम्बन्धशोभनः सीतावियोगव्यग्रश्च जटायुवधमोक्षदः शबरीपूजितो भक्त हनुमत्प्रमुखावृतः दुन्दुभ्यस्थिप्रहणनः सप्ततालविभेदनः सुग्रीवराज्यदो वाली घाती सागरशोषणः सेतुबन्धनकर्ता च विभीषणहितप्रदः रावणादिशिरच्छेदी राक्षसाघौघनाशकः सीताभयप्रदाता च पुष्पकागमनोत्सुकः अयोध्यापतिरत्यन्त सर्वलोकसुखप्रदः मथुरापुरनिर्माता सुकृतज्ञस्वरूपदः जनकज्ञानगम्यश्च एलान्तः प्रकटश्रुतिः ऐहयान्तकरो रामो दुष्टक्षत्रविनाशकः सोमवंशहितैकात्मा यदुवंशविवर्धनः। दशम स्कन्धीय पूर्वार्धनामानि परब्रह्मावतरणः केशवः क्लेशनाशनः भूमिभारावतरणो भक्तार्थाखिलमानसः सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत् भूमिष्ठ परमानन्दो देवकी शुद्धिकारणम् वसुदेव ज्ञाननिष्ठ समजीव निवारकः सर्ववैराग्यकरण स्वलीलाधार साधकः मायाज्ञापनकर्ता च शेषसंहार संभृतिः भक्तक्लेशपरिज्ञाता तन्निवारण तत्परः आविष्ट वसुदेवांशो देवकी गर्भभूषणं पूर्णतेजोमयः पूर्णः कंसाधृस्य प्रतापवान् विवेक ज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः भक्तिमार्गप्रतिष्ठता विद्वन्मोहप्रवर्तकः मूलकालगुणद्रष्टा नयनानन्दभाजनं
वसुदेव सुखाब्धिश्च देवकी नयनामृतं पितृमातृस्तुतः पूर्व सर्ववृत्तान्तबोधकः गोकुलागतिलीलाप्त वसुदेवकरस्थितिः सर्वे सत्त्वप्रकटनो मायाव्यत्ययकारकः ज्ञानमोहितदुष्टेशः प्रपञ्चास्मृतिकारणम् यशोदानन्दनो नन्द भाग्यभूगोकुलोत्सवः नन्दप्रियो नन्दसूनुर्यशोदायाः स्तनन्धयः पूतनासुपयः पाता मुग्धभावातिसुन्दरः सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः गोपालाश्चर्यरसकृच्छक्टासुरखण्डनः नन्दव्रजजनानन्दी नन्दभाग्यमहोदयः तृणावर्तवधोत्साहो यशोदाज्ञानविग्रह बलभद्रप्रियः कृष्णः सकर्षणसहायवान् रामानुजो वासुदेवो गोष्ठाङ्गणगतिप्रियः किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः नवनीतप्रियो गोपी मोहसंसारनाशकः गोपबालकभावज्ञश्चौर्यविद्याविशारदः मत्सनाभक्षणलीलास्य माहात्म्यज्ञानदायकः धराद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः दामोदरो भक्तवत्स्यो यमलार्जुनभञ्जनः बृहद्वन्महाश्चर्यो वृन्दावनगतिप्रियः वत्सघाती बालकेलिर्वकासुरनिषूदनः अरण्यभोक्ताप्यथवा बाललीलापरायणः प्रोत्साहजनकश्चैव मघासुरनिषूदनः व्यालमोक्षप्रदः पुष्टो ब्रह्ममोहप्रवर्धनः अनन्तमूर्ति सर्वात्मा जङ्गमस्थावराकृतिः ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः पौगण्डलीलाभिरतिर्गोचारणपरायणः वृन्दावनलतागुल्म वृक्षरूपनिरूपकः नारद ब्रह्म प्रकटनो वयः प्रतिकृतिष्वनः बर्हिनृत्यानुकरणो गोपालानुकृतिष्वनः सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः तरुमूलकृताशेष तल्पशायी सखिस्तुतः गोपालसेवितपदः श्रीलालितपदाम्बुजः गोपसम्प्रार्थितफला दाननाशितधेनुकः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दृष्टिसञ्जीविताशेष गोपिकाप्रियः लीलासम्पीतदावाग्निः प्रलम्बवदपण्डितः दावाग्न्यावृतगोपाल दृष्ट्याच्छादनवह्निपः वर्षा शरद्विभेति श्रीर्गोपीकामप्रबोधकः गोपीरत्नस्तुताशेष वेणुवाद्यविशारदः कात्यायनी व्रतव्याज सर्वभावाश्रिताङ्गनः सत्सङ्गतिस्तुतिव्याजस्तुत
वृन्दावनाङ्घ्रिपः गोपक्षुच्छान्ति संव्याज विप्रभार्या प्रसादकृत् हेतु प्राप्तेन्द्रयागस्व कार्यगोसवबोधकः शैलरूपकृताशेष रसभोगसुखावह लीलागोवर्धनोद्धार पालितस्वव्रजप्रियः गोपस्वच्छन्दलीलार्थ गर्गवाक्यार्थबोधकः इन्द्रधेनुस्तुतिप्राप्त गोविन्देन्द्राभिधानवान् व्रतादिधर्मसंसक्त नन्दक्लेशविनाशकः नन्दादिगोपमात्रेष्ट वैकुण्ठगतिदायकः वेणुवादस्मरक्षोभ मत्तगोपीविमुक्तिदः सर्वभावप्राप्तगोपी सुखसंवर्धनक्षमः गोपीगर्वप्रणाशार्थ तिरोधानसुखप्रदः कृष्णभावव्याप्तविश्व गोपीभावितवेषधृक् राधाविशेषसंभोग प्राप्तदोषनिवारकः परमप्रीतिसङ्गीत सर्वाद्भुतमहागुणः मानापनोदनाक्रन्द गोपीदृष्टिमहोत्सवः गोपिकाव्याप्तसर्वाङ्गः स्त्रीसम्भाषाविशारदः रासोत्सवमहासौख्य गोपीसम्भोगसागरः जलस्थलरतिव्याप्त गोपीदृष्ट्याभिपूजितः शास्त्रानपेक्षकामैक मुक्तिद्वारविवर्धनः सुदर्शनमहासर्पग्रस्तनन्दविमोचकः गीतमोहितगोपीधृक् शङ्खचूडविनाशकः गुणसङ्गीतसन्तुष्टिर्गोपीसंसारविस्मृतिः अरिष्टमथनोदैत्य बुद्धिव्यामोहकारकः केशीघाती नारदेष्टो व्योमासुरविनाशकः अक्रूरभक्तिसंराद्ध पादरेणुमहानिधिः रथावरोहशुद्धात्मा गोपीमानसहारकः हृत्सन्दर्शिताशेष वैकुण्ठाक्रूरसंस्तुतः मथुरागमनोत्साहो मथुराभाग्यभाजनं मथुरानगरी शोभा दर्शनोत्सुकमानसः दुष्टरञ्जकघाती च वायकार्चितविग्रहः वस्त्रमालाशुशोभाङ्गः कुब्जालेपनभूषितः कुब्जासुरूपकर्ता च कुब्जारतिवरप्रदः प्रसादरूपसन्तुष्टो हरकोदण्डखण्डनः शकलाहतकंसाप्त धनुरक्षकसैनिकः जाग्रत्स्वप्नभयव्याप्त मृत्युलक्षणबोधकः मथुरामल्ल ओजस्वी मल्लयुद्धविशारदः सद्यः कुवलयापीड घाती चारुणमर्दनः लीलाहतमहामल्लः शलस्तोषलघातकः कंशान्तकोजितामित्रो वसुदेवविमोचकः ज्ञाततत्त्वपितृज्ञान मोहनामृतवाङ्मयः उग्रसेनप्रतिष्ठाता यादवादिविनाशकः नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः गुरुशुश्रूषणपरो विद्यापारमितेश्वरः सान्दीपनिमितापत्य दाता कालान्तकादिचित् गोकुलाश्वासनपरो यशोदानन्दपोषकः गोपिकाविरहव्याज मनोगतिरतिप्रदः समुद्भवभ्रमर्वाक् गोपिकामोहनाशकः कुब्जारतिप्रदो क्रूर पवित्रीकृतभूगृहः पृथा दुःखप्रणेता च पाण्डवानां सुखप्रदः दशस्कन्धीय उत्तरार्धनामानि जरासन्धसमानीत सैन्यघातविचारकः यवनव्याप्तमथुरा जनदत्तकुशस्थलिः द्वारकाद्भुतनिर्माण विस्मायितसुरासुरः मनुष्यमात्रभोगार्थ भूम्यानीतेन्द्रवैभवः यवनव्याप्तमथुरा निर्गमानन्दविग्रहः मुचुकुन्द महाबोध यवनप्राणदर्पः
मुचुकुन्दस्तुताशेष गुणकर्म महोदयः फलप्रदानसन्तुष्टिर्जन्मान्तरितमोक्षदः शिवब्राह्मणवाक्याप्त जयभीतिविभावनः प्रवर्षणप्रार्थिताग्नि दानपुण्यमहोत्सवः रुक्मिणीरमणः काम प्रताप्रद्युम्नभावनः स्यमन्तकमणिव्याज प्राप्तजाम्बवतीपतिः सत्यभामा प्राणपतिः कालिन्दीरतिवर्धनः मित्रवृन्दापतिः सत्यापतिर्वृषनिषूदनः भद्रावाञ्छितभर्ता च लक्ष्मणावरणक्षमः इन्द्रादिप्रार्थितवध नरकासुरसूदनः मुरारिः पीठहन्ता च ताम्रादिप्राणहारकः षोडस्त्रिसहस्रेशच्छत्रकुण्डलदानकृत् पारिजातापहरणो देवेन्द्रमदनाशकः रुक्मिणी सम सर्वस्त्री साध्यभोगरतिप्रदः रुक्मिणीपरिहासोक्ति वाक्तिरोधानकारकः पुत्रपौत्रमहाभाग्य गृहधर्मप्रदर्शकः शम्बरान्तक सत्पुत्र विवाह हतरुक्मिकः उषापहृत पौत्रश्री प्राणबाहुनिवारकः शीतज्वरभयव्याप्त ज्वरसंस्तुतषड्गुणः शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः नृगपापप्रभेता च ब्रह्मस्वगुणदोषदृक् विष्णुभक्तिविरोधैक ब्रह्मस्वविनिवारकः बलभद्राहितगुणो गोकुलप्रीतिदायकः गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः वाक्यातिगामी यमुना हलार्कर्षणवैभवः पौण्ड्रकत्याजितस्पर्धः काशीराजविभेदनः काशीनिदाहकरणः शिवभस्मप्रदायकः द्विविध प्राणघाती च कौरवाखर्वगर्वनुत् लाङ्गलाकृष्टनगरी संविघ्नाखिलनागरः प्रपन्नाभयदः शाम्ब प्राप्तसन्मानभाजनं नारदान्विष्टचरणो भक्तिविक्षेपनाशकः सदाचारैकनिलयः सुधर्माध्यासितासनः जरासन्धावरुद्धेन विज्ञापितनिजक्लमः मन्त्युद्धवादिवाक्योक्तप्रकारैकपरायणः राजसूयादिमख कृत्सम्प्रार्थितसहायकृत् इन्द्रप्रस्थप्रयाणार्थ महत्संभारसंभृतिः जरासन्धवधव्याज मोचिताशेषभूमिपः सन्मार्गबोधको यज्ञक्षितिवारणतत्परः शिशुपालहतिव्याज जयशापविमोचकः दुर्योधनाभिमानाब्धि शोषबाणवृकोदरः महादेववरप्राप्त पुरुषाल्वविनाशकः दन्त्रवक्त्रवदव्याज विजयाघौगनाशकः विदुरथप्राणहर्ता न्यस्तशस्त्रास्त्रविग्रहः उपधर्मविलिप्ताङ्ग श्रुतघाती वरप्रदः बल्वलप्राणहरण पालितश्री श्रुतिक्रियः सर्वतीर्थाघनाशार्थ तीर्थयात्राविशारदः ज्ञानक्रियाविभेदेष्ट फलसाधनतत्परः सारथ्यादिक्रियाकर्ता भक्तवत्स्यत्वबोधकः सुदामरङ्कभार्यार्थ भूम्यानीतेन्द्रवैभवः रविग्रहनिमित्ताप्त कुरुक्षेत्रैकपावनः नृपगोपसमस्तस्त्री पावनार्थाखिलक्रियः ऋषिमार्गप्रतिष्ठाता वसुदेवमखप्रियः वसुदेवज्ञानदाता देवकीपुत्रदायकः अर्जुनस्त्रीप्रदाता च बहुलाश्वस्वरूपदः श्रुतदेवेष्टदाता च सर्वश्रुतिनिरूपितः महादेवाद्यतिश्रेष्ठो भक्तिलक्षणनिर्णयः विकग्रस्तशिवत्राता
नानावाक्यविशारदः नरगर्वविनाशार्थ धृतब्राह्मणबालकः लोकालोकप्रस्थानस्थितबालकदायकः द्वारकास्थ महाभोग नानास्त्रीरतिवर्धनः मनस्तिरोधानकृतव्यग्रस्त्रीचित्तभावितः। 11 स्कन्धीयनामानि मुक्तिलीलाविहरणो मौशलव्याजसंहृतिः। श्रीभागवतधर्मादि बोधको भक्तिनीतिकृत् उद्धवज्ञानदाता च पंचविंशतिधा गुरुः आचारमुक्तिभक्त्यादि वक्ता शब्दोद्भवस्थितिः हंसो धर्मप्रवक्ता च सनकाद्युपदेशकृत् भक्तिसाधनवक्ता च योगसिद्धिप्रदायकः नानाविभूतिवक्ता च शुद्धधर्मावबोधकः मार्गत्रयविभेदात्मा नानाशङ्कानिवारकः भिक्षुगीताप्रवक्ता च शुद्धसाङ्ख्यप्रवर्तकः मनोगुणविशेषात्मा ज्ञापकोक्तपुरुरवाः पूजाविधिप्रवक्ता च सर्वसिद्धान्तबोधकः लघुस्वमार्गवक्ता च स्वस्थानगतिबोधकः यादवाङ्गोपसंहर्ता सर्वाश्चर्यगतिक्रियः। 12 स्कन्धीयनामानि कालाधर्मविभेदार्थ वर्णनाशनतत्परः बुद्धो गुप्तार्थवक्ता च नानाशास्त्रविधायकः नष्टधर्ममनुष्यादि लक्षणज्ञापनोत्सुकः आश्रयैकगतिज्ञाता कल्किः कलिमलापः शास्त्रवैराग्यसम्बोधो नानाप्रलयबोधकः विशेषतः शुकव्याज परीक्षितज्ञानबोधकः सुकेष्टगतिरूपात्मा परीक्षितदेहमोक्षदः शब्दरूपो नादरूपो वेदरूपो विभेदनः व्यासः शाखाप्रवक्ता च पुराणार्थप्रवर्तकः मार्कण्डेयप्रसन्नात्मा वटपत्रपुटेशयः महादेवस्वरूपश्च भक्तिदाता कृपानिधिः आदित्यान्तर्गतः कालो द्वादशात्मासु पूजितः श्रीभागवतरूपश्च सर्वार्थफलदायकः इतीदं कीर्तनीयस्य हरेर्नाम सहस्रकं 75विस्तीर्णं पुराणान्तरभाषितं य एतत्प्रातरुत्थाय श्रद्धावान् सुसमाहितः जपेदर्थाहितमतिः स गोविन्दपदं व्रजेत् सर्वधर्मविनिर्मुक्तः सर्वसाधनवर्जितः एतद्धारणमात्रेण कृष्णस्य पदवीं व्रजेत् हर्यावेशितचित्तेन श्रीभागवतसागरात् समुद्धृतानि नामानि चिन्तामणिनिभानिः कण्ठस्थितान्यर्थदीप्त्या बाधन्ते ज्ञानजं तमः भक्तिं श्रीकृष्णदेवस्य साधयन्ति विनिश्चितम् किं बहुक्तेन भगवान् नाम विस्तुतसद्गुणः आत्मभावं नयत्याशु भक्तिं च कुरुते दृढां यः कृष्णभक्तिमिह वाञ्छति साधनोगैर्नामानि भासुर्यशसांसि जपेत्स नित्यं तं वै हरि स्वपुरुषं कुरुतेति शीघ्रमात्मार्पणं समधिगच्छति भावतुष्टः श्रीकृष्ण कृष्ण सख विष्णुविसाविनिर्धुग् राजन्य वंशदहनानपवर्यवीर्य गोपवनिता व्रजभीत्यगीत तीर्थश्रवः श्रवणमङ्गलपाहि भीत्यान् इति श्रीभागवतसारसमुच्चये वैश्वानरोक्त पुरुषोत्तम सहस्रनाम सम्पूर्णम्।